चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ते नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां
सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी
अद्वैताम् अमृतवर्षिणीम् हरिहरब्रह्मादिदेववन्दिताम् सत्याम् सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां
चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ॐ चित्रायै नमः। सर्वशुभकरत्यै नमः।
चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां
सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी
अद्वैताम् अमृतवर्षिणीम् हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम् चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनाम् सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृताम्
चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दिताम् सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेव वन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः।
चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी भावगे। ओम चित्रागे नमः। सर्वशुभकरत्ये नमः। चित्रां सन्ततकमलवदना अम्बर अलङ्कृतां चित्रपां परदेवतां स्मितमुखीं चिन्ताकुलध्वंसिनी अद्वैताम् अमृतवर्षिणीं हरिहरब्रह्मादिदेववन्दितां सत्यां सामजराजमन्तगमनां सर्वेश्वरी